अस्तु यथाक्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अस्तु, सर्वेषां स्वागतम्। अद्य वयं अस्माकं पुस्तकात् अस्तु शिक्षापुस्तके कथाद्वयम् अस्ति। कथाद्वयं कथायाः अस्तु, प्रथमायाः कथायाः नाम शिशुपालवधम् इति। शिशुपालवधम् इति। द्वितीयः तु किरातार्जुनीयम् इति। वयम् अद्य प्रथमां कथां पठिष्यामः। तत्र किञ्चित् अहं तस्य परिचयं कारयामि। माघः इति कविः, प्रसिद्धः कविः निवसति स्म। सः प्रायः 6तमे शतके अथवा 7तमे शतके न्यवसत्। तेन रचिताम् एतां कथां वयं पठामः। वस्तुतः माघः तु उत्तरभारतीये निवसति स्म। तस्य वैशिष्ट्यं किम् इति किञ्चित् अहं वदामि। अत्र अस्तु, संस्कृतकेन्द्रे बहवः कवयः आसन्, तथापि प्रत्येकं कवेः कोऽपि विशेषः अस्ति। अत्र एकं श्लोकं, प्रसिद्धं श्लोकं पठामः। दण्डिनः पदलालित्यं। तदेव तदेव। अस्तु, हेमा महोदय, भवती एव पठतु। अहं चिन्तयामि भवती पूर्वम् एतं श्लोकं पठितवती। तत्र एका व्योमा लैब्स् मध्ये एका कक्षा अपि प्राचलति कवेः विषये। अस्तु, उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। अस्तु इति अस्तु, उपमा नाम किम्? उपमा कंपैरिजन, I mean कालिदासः प्रसिद्धः उपमा उपमेय इति। भारवेः रचनेषु तु अर्थगौरवं प्रसिद्धमासीत्। दण्डिनः पदलालित्यं, the way he used words was very this thing, whereas Magha had all these three qualities. That is what it says. अस्तु, एवं पदलालित्यम् आङ्ग्लभाषायां वयं वर्ड् प्ले इति वदामः किल, तथा। अस्तु, माघे सन्ति त्रयो गुणाः। अस्तु, इदानीम् अस्माकं पुस्तके शिशुपालवधम् इत्यस्य कथा 5 अध्यायेषु विभक्ता भवति। अतः 5 भागाः सन्ति। वयं प्रत्येकं भागम् इदानीं पठामः। किञ्चित् झटिति गच्छामः इति चिन्तयामि, यतः सुलभमेव दृश्यते। अस्तु, इदानीं अस्तु, अद्य शैलजा भवान् कृतवान् एकवारं? आम् आम्, अहं कृतवान्। सत्यं, वयं प्रथमं अस्तु भागद्वयं कृतवन्तः इति
स्मरामि काव्यकथा प्रथमं नारदस्य आगमनम् अपि च किम् अस्ति अत्र मन्त्रालोचनं भागद्वयं वयं कृतवन्तः इति स्मरामि तथापि इदानीं वयं भागान् कुर्मः अतः किञ्चित् पुनस्मरणार्थं वयं सर्वं पुनः पठिष्यामः अस्तु इदानीं अस्तु शैलजा पुस्तके कस्मिन् पाठे अस्ति पुस्तके तु सर्वेषु Page 11. सन्ति Page 11 in the book, Shiksha book. Page 11 वा आम् सत्यं Shiksha. आमामां नारदस्य आगमनम् अस्तु भवती शैलजा महोदय भवती एव प्रारम्भं करोति वा कृपया शिशुपालवधं नारदस्य आगमनं भगवान् श्री विष्णुः लोकरक्षणाय कृष्णावतारं गृहीतवान् सः वसुदेवस्य पुत्रो जातः द्वारकायाश्च नृपः अभवत् कदाचित् श्रीकृष्णं द्रष्टुं नारद महर्षिः द्वारकाम् आगतवान् कृष्णः नारदं पूजितवान् योगक्षेमं च अपृच्छत् नारद मुनिः एवम् उक्तवान् कृष्ण भवान् सर्वं जानाति सर्वज्ञो हि भवान् तथापि देवेन्द्रस्य सन्देशं गृहीत्वा आगतोऽस्मि कृपया श्रूयताम् इति पुरा हिरण्यकशिपुर्नाम दैत्यो लोकान् पीडयति स्म अखिलोऽपि लोकः तस्मात् भीतः तदा भवान् नरसिंहावतारं गृहीत्वा तं राक्षसं नखैः छित्त्वा हतवान् मृतः हिरण्यकशिपुः जन्मान्तरे रावणो जातः पुनरपि जनान् मुनीन् च पीडयितुम् आरब्धवान् भवानपि पुनः दशरथस्य पुत्रः श्रीरामो भूत्वा सीतापहारकं तं हतवान् तथा यथा लोके नटः अन्यं वेषं धृत्वा रङ्गभूमिम् आगच्छति तथा स राक्षसः इदानीं शिशुपाल इति नाम्ना उत्पन्नः तस्य दौर्जन्यम् असहनीयम् जनाः दुःखिताः सन्ति पूर्वं यथा भवान् राक्षससंहारं कृत्वा लोकोपकारं कृतवान् तथा इदानीमपि शिशुपालस्य वधं करोतु इति इन्द्रसन्देशं नारदः श्रावितवान् श्रीकृष्णः नारदस्य वचनं श्रुत्वा तथास्तु इत्यङ्गीकृतवान् सन्तोषेण नारद महर्षिः द्वारकानगरात् निवृत्तवान् अस्तु उत्तमं भवती बहु सम्यक् पठति अत्र प्रश्नाः सन्ति तदपि उत्तरितुं शक्यते वा श्रीकृष्णं द्रष्टुं कः आगतवान् नारद महर्षिः आगतवान् श्रीकृष्णं द्रष्टुं नारदः कस्य सन्देशं गृहीत्वा आगतवान् नारदः देवराजस्य इन्द्रस्य सन्देशं गृहीत्वा आगतवान् रावणः पूर्वजन्मनि कः आसीत् रावणः पूर्वजन्मनि हिरण्यकशिपुः आसीत् कस्य दौर्जन्यम् असहनीयं शिशुपालस्य दौर्जन्यम् असहनीयम् शिशुपालस्य वधात् किं भविष्यति लोकोपकारं भविष्यति अस्तु उत्तमम् धन्यवादः अस्तु अत्र तर्हि शिशुपालः एव पूर्वजन्मनि रावणः अपि आसीत् तदनन्तरं हिरण्यकशिपुः अपि आसीत् वा अस्तु प्रथमं हिरण्यकशिपुः अनन्तरं रावणः अनन्तरमेव शिशुपालः तदनन्तरं ते वैकुण्ठे द्वारपालकाः के रावण कुम्भकर्ण तादृशं हिरण्यकशिपुः हिरण्याक्षः शिशुपालः जरासन्धः एवं सनत्कुमारः तादृशं चत्वारः बालाः आगतवन्तः विष्णुं द्रष्टुं वैकुण्ठम् आगतवन्तः द्वारपालः तेषाम् अनुमतिं न दत्तवन्तः अतः शापं प्राप्तवन्तः
तदा विष्णुः उक्तवान् शीघ्रं मम समीपे आगमनीयं वा तर्हि एवं विरोध भावेन मामेव सर्वदा स्मरन्तु तर्हि शीघ्रम् अहं वदिष्यामि तर्हि शीघ्रं मम समीपे आगन्तुं शक्नोमि। ओ एवं वा, अस्तु अस्तु, धन्यवादः, बहु सम्यक्तया बहु उक्तवती। अहम् एतत् न ज्ञातवान्, द्वारपालकौ, अस्तु अस्तु, तर्हि अग्रिमं भागं गच्छामः। अस्तु, अत्र भवन्तः सर्वे अवगतवन्तः इति चिन्तयामि। अत्र प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु, वयम् अग्रे गच्छामः। अस्तु, प्रथमः भागः समाप्तः। इदानीं मन्त्रालोचनं। प्रथमे भागे नारदमुनिः तत्र विष्णुं प्रति गत्वा एतत् सर्वं प्रार्थितवान्। यत्र शिशुपालः इति एकः अस्ति, कृपया तं हन्तुम् अवतरतु इति विष्णुः अपि अङ्गीकृतवान् इति। अस्तु, एवम्। इदानीं द्वितीयः भागः। अस्तु, कः पठति? अद्य शारदा महोदय, भवती पठितुम् इच्छति वा? अस्तु, अहं पठामि। एतस्य पृष्ठसङ्ख्या अस्ति 31 इति। 31 मन्त्रालोचनं। यदा नारदमुनिः द्वारकानगरात् निवृत्तवान् तथैव इन्द्रप्रस्थनगरात् युधिष्ठिरः अन्यं सन्देशं श्रीकृष्णाय प्रेषितवान्। युधिष्ठिरः राज्यसूययागं कर्तुं सङ्कल्पं कृतवान् आसीत्। यागस्य मध्ये विघ्नः भवति इति धर्मराजः भीतः आसीत्। अतः सः श्रीकृष्णम् आहूतवान्। श्रीकृष्णः चिन्तितवान्, एकत्र देवकार्यम्, अन्यत्र बन्धुकार्यं, किं करोमि इति सन्देहः उत्पन्नः। समस्यां परिहर्तुं सः मन्त्रालोचनं कर्तुं निश्चितवान्। ज्ञानवृद्धः उद्धवः अग्रजः बलरामः च आगतवन्तौ। त्रयो मिलित्वा आलोचनम् अकुर्वन्। श्रीकृष्णः नारद महर्षि देवेन्द्रस्य सन्देशं गृहीत्वा आगतवान्। Page is not clear. Yeah. दुष्टशिशुपालस्य वधः करणीयः इति सूचितवान्। युधिष्ठिरौ यागाय माम् आहूतवान्। तस्य विघ्नभयम् अस्ति। एवं कार्यद्वयं सम्प्राप्तम्। धर्मराजस्य अनुजाः वीराः शूराः च। तस्मात् धर्मराजः तेषां साहाय्येन यागं करोति। शिशुपालः तु दुष्टः दिने दिने वर्धते। नीतिकारः वदन्ति, व्याधि वर्धमानः शत्रु च न अपेक्षणीयाः इति। अयं मम अभिप्रायः। अत्र युक्तायुक्तं विचार्य कथयन्तु इति उक्तवान्। अतः वर्तमानान् प्रश्नान् युधिष्ठिरः किं कर्तुं सङ्कल्पितवान् आसीत्? युधिष्ठिरः राजसूययागं कर्तुं सङ्कल्पितवान् आसीत्। धर्मराजस्य भीतिः का? धर्मराजस्य भीतिः यागभङ्गं भवति इति धर्मराजस्य भीतिः। आम्, सत्यं सत्यं, यागस्य मध्ये विघ्नः भवति। आम्, विघ्नः भवति इति धर्मराजस्य भीतिः। सत्यं। मन्त्रालोचनार्थं कौ आगतौ? मन्त्रालोचनार्थम् उद्धवः,
three people. अग्रजः बलरामः, उद्धवः, ज्ञानवृद्धः च आसीत्। ज्ञानवृद्धः उद्धवः, ज्ञानवृद्धः उद्धवः, अग्रजः बलरामः च आगतवन्तौ। अस्तु। अनन्तरं देवेन्द्रः किं सूचितवान्? देवेन्द्रः, what is that? I want to page it down. देवेन्द्रः किं सूचितवान्? शिशुपालवधं कर्तुं सूचितवान्। अस्तु, आं, सत्यं। कौ न उपेक्षणीया, कौ न उपेक्षणीयो, व्याधिः वर्धमानः, शत्रु च न उपेक्षणीयो। उत्तमम्। अस्तु, धन्यवादः। अग्रे वयं गच्छामः। तृतीयः भागः इदानीम्। अस्तु, कः? भाग्या महोदय, भवती एतद् पठति वा? आम् महोदय। 51 तमे पुटे। 1 minute, Hagridji. व्याधिः वर्तमानः। What is that? व्याधिः वर्तमानः शत्रुः। I think that Vardhamana can be used for both. Vardhamana Shishupalaha eva. Vyadihi also. For that also growing disease and growing enemy. It can be before used that for it both. said we use that in the context of Shishupala, right? Shishupala stu dushtaha dine dine vardate. So that's why Vardhamana. But आम्, अस्तु। यत् हेमा महोदय वदति तदपि सम्यक्। We can use this word as common for both. For common adjective for both. अस्तु। Hagridji, what is your explanation to that? व्याधिः वर्तमानः। वर्धमानः शत्रुः, यथा शैलजा महोदय उक्तवती, वर्धमानः शत्रुः इत्युक्ते यः शत्रुः grows in power. शक्तिः वर्धते, तं शत्रुं न किम् उपेक्षां न कुर्मः। एवं तथा एव व्याधिः अपि। So do not ignore the vyadi or a growing enemy इति अर्थः। अस्तु, भाग्या महोदय, भवती तृतीयं भागं पठति वा? इन्द्रप्रस्थप्रयाणं। श्रीकृष्णस्य वचनं श्रुत्वा बलरामः स्वाभिप्रायं कथितवान्। इदानीं जैत्रयात्रा उचिता न तु यज्ञयात्रा। शिशुपालः केवलं लोकपीडकः न, तवापि शत्रुः। पूर्वं सः रुक्मिणीं तव भार्याम् उपेक्षितवान्, सा न प्राप्ता। अपेक्षितवान् सा न प्राप्ता। अतः कुपितः सः सदा तवाहितमेव चिन्तयति। तव अहितमेव चिन्तयति। एवं बहुवारं सः अपराधं कृतवान्। तस्य क्षमा नोचिता न उचिता। प्रथमं सः हन्तव्यः। युधिष्ठिरः यागं करोतु अथवा त्यजतु। युधिष्ठिरः यागं करोतु अथवा त्यजतु। अस्माकं स्वार्थं वयं साधयाम इति दृढं स्वाभिप्रायं प्रकाशितवान्। सभामन्दिरे प्रतिध्वनिः श्रुतः। चित्रदेवताः अपि बलरामस्य अभिप्रायम् एव उक्तवत्यः इव। अस्तु, किम्? Who are चित्रदेवताः? चित्रदेवताः
सभा मण्डपे ये चित्राणि सन्ति ते एव चित्रदेवताः, ताः एव चित्रदेवताः। देवताः चित्ररूपेण तत्र सभामन्दिरे भवन्ति किल, they are painted in the wall. उक्तवत्यः इव, so I was thinking प्रतिध्वनिः श्रूयते सर। okay, goddesses, प्रतिध्वनि। okay. अत्र लिखितं goddesses in pictures on in the pictures, yeah, चित्रदेवता। because उक्तवत्यः इति स्त्रीलिङ्गे yeah, स्त्रीलिङ्गे, so it is goddesses, yeah, because devataah could be masculine also, but उक्तवत्यः इति दत्तम्, अतः देवताः स्त्रीलिङ्गे अस्ति, goddesses. अनन्तरम् उद्धवः स्वमतं कथितवान्। भवती एतस्य परिच्छेदस्य अर्थम् अवगच्छति किल? So Balarama expressed his opinion, स्वाभिप्रायं कथितवान्। Jaitra Yatra, okay, instead of waging a war, right, it's better to do Yajna Yatra, right, is what न इदानीं जैत्र यात्रा उचिता, the war is uchita, appropriate. Oh, war is okay, uchita, not to Yajna Yatra, okay, sorry, Jaitra Yatra is appropriate, okay. Shishupalaha kevalam lokapidahah, okay, he's not just a lokapidakah, he is also your enemy, okay. Purvah sah Rukminim tava bharyam apekshitavan, okay, saha Sri Krishnasya bharya Rukmini ichchati aichat, किन्तु न प्राप्ता सा न प्राप्ता, अतः शिशुपालः श्रीकृष्णस्य प्रति कुपितः अस्ति, क्रोधः भवति, एवं बहुवारं सः अपराधं कृतवान्, अपराधं किं मिस्टेक् अथवा इन्सल्ट् तथा इन्सल्ट्, ओके, misbehaved, yeah, अनुचितः व्यवहारः, 18 वारं वा? अस्तु, 18 वारं किल? मामां, yeah, that's right, yeah. Is it like he says, I think 99 times, and then he says if you say, then he will have to be killed, Rama. Yeah, but 18 times he tried to revoke Sri Krishna because of Rukmini. एवम् अस्तु, provoke. Okay. अपराध तस्य क्षमा न उचिता, तेन कारणेन क्षमा कर्तुम् उचितं न, प्रथमं सः हन्तव्यः, शिशुपालस्य वधः करणीयः, युधिष्ठिरः सः हन्तव्यः न क्षन्तव्यः, वदितुं क्षन्तव्यः, युधिष्ठिरः यागं करोतु अथवा त्यजतु, सः किमपि करोतु, okay, he may do whatever, right, okay. So Balarama vadati, don't be concerned about Yudhishthira, let him do the yaga or not. Let him do the yaga or not, yeah, okay, got it. Asmakam swartham vayam sadhayama. We will look at our interest, right, is what it means, sadhayama. We will achieve our interest. Iti drudam swaviprayam prakashitavan. Tasya abhiprayam vyaktam karoti. Balaramaha. Sabha mandire pratidvanihi shrutaha. अन्यः अपि तस्य अभिप्रायं they supported it, or they
Pratidvanihi, the echo was Pratidvani heard. is clap, right? Clap. अङ्गीकुर्वन्ति अङ्गीकृतवन्तः या अङ्गीकृतवन्तः चित्रदेवताः अपि बलरामस्य अभिप्रायम् एव उक्तवत्यः एव यथा चित्रपटे देवताः अपि बलरामस्य अभिप्रायस्य समर्थनं कृतवन्तः सत्यं सत्यं सो वस्तुतः अत्र सभामन्दिरे प्रतिध्वनिः श्रुतः यत् बलराम उक्तवान् तस्य प्रतिध्वनिः आगता echo was as though the pictures on the wall also are agreed. As though the walls are agreed. The pictures are as if. Astu? Okay, so I thought everybody else was clapping. Okay. So it's his words echoed and it sounded as though the goddesses from the pictures were saying the same thing. Okay. Wow, beautiful. Anantaram should I go ahead? Amam, kripaya. Anantaram Uddhavah Swamatam Kathitavan. Kevalam Utsahaha na कार्यसाधकः क्षमा अत्यन्तम् आवश्यकी त्वरा न कर्तव्या अल्पस्य विषयस्य कृते बहु प्रयासः न उचितः मूषकं ग्रहीतुं पर्वतस्य खननमिव अपि च शिशुपालस्य समीपे राजसमूहः अस्ति अतः सः जेतुं न सुलभः किंच भवान् यागाय यदि न गच्छति तदा बन्धुद्रोहः भवति यागे एव युद्धावकाशः भविष्यति तत्रैव शिशुपालः हन्तव्यः पूर्वं भवान् शिशुपालस्य अम्बायै एकं प्रतिज्ञावचनं दत्तवान् शिशुपालस्य 100 अपराधान् मृष्यामि इति यदि ततः पूर्वं तस्य हननं भविष्यति तर्हि तव प्रतिज्ञाभङ्गः भविष्यति अतः यागयात्रा उचिता तदा कार्यद्वयमपि भविष्यति इति उद्धवः युक्तिवचनम् उक्तवान् श्रीकृष्णः उद्धवस्य वचनेन सन्तुष्टः अभवत् सः यज्ञयात्रां कर्तुं निश्चितवान् इन्द्रप्रस्थं प्रति प्रयाणम् आरब्धवान् च अनन्तरं किं वृक्ष्यामि to forgive I guess वृक्ष्यामि is to forgive I think right Shashipalasya shatam aparadhava so he promises Shashipala's mother that he will forgive 100 mistakes of Shishupala, right? Endure, okay, saha. Okay. Mrishyami is sahit. To tolerate, to bear, to endure. To bear, yeah, to forgive, yeah. Astu. So, Balarama dhatu or mrish dhatu? Mru. Mrishyati atra uchyate. Mrish titikshayam iti. To bear, yeah, to forgive. Titiksha. Balaramasya anantaram Uddhavah tasya abhiprayam vyaktavan. सः कथितवान् केवलं यागं गन्तुं केवलम् उत्साहः न कार्यसाधकः अपि right is that what he is saying केवलम् उत्साहः न कार्यसाधकः क्षमा अत्यन्तं आवश्यकी so it's important to wait or be patient I think right is what he's saying tvara na kartavya what is another word kim tvara na kartavya va yeah
sahasa Should not rush. should not rush, should not be in a rush. haste. Any other, okay. Grata. Huh? Say that again, Hema Mahadev. Did you? I thought she said another word. Okay. Jatiti na kartavyat. झटिति न कर्तव्यः अस्ति। झटिति न कर्तव्यः, ओके। अल्पस्य विषयस्य कृते बहु प्रयासः न उचितः। ओके, एषः अल्पः विषयः, शिशुपालः वदः अल्पः विषयः, तस्य कृते अधिकं प्रयासं कर्तुं न उचितम्। अधिकः प्रयासः न उचितः। यथा मूषकं ग्रहीतुं बहु पर्वतस्य खननं, digging to dig a mountain for killing a mouse, to grabbing a mouse. अपि च शिशुपालस्य समीपे राजसमूहः अस्ति। शिशुपालः एकः एव नास्ति, तस्य समीपे राजसमूहः अपि अस्ति। तस्य कृते त्वरा न कर्तव्या। अतः सः जेतुम् अपि सुलभः नास्ति। अथवा यागः न गच्छति चेत् बन्धुद्रोहः अपि भविष्यति। यागः एव युद्ध अवकाशः अपि यागे युद्धावकाशः, यागे एव okay, at the right, at the yagam yuddha okay, so you can take an opportunity, right? There will be an opportunity for war. तत्र एव शिशुपालः हन्तव्यः। सो शिशुपालं यागे हननं कर्तुं अवकाशः भविष्यति। पूर्वः भगवान् शिशुपालस्य ओके, पूर्वं श्रीकृष्णः शिशुपालस्य माता मात्रे एकं प्रतिज्ञा करोति। एका प्रतिज्ञा, सत्यम्, एकां प्रतिज्ञां कृतवान्। शिशुपालस्य 100 अपराधान् क्षमे I will bear, sahe tata. Okay, kshame, is it? Okay, aham kshame. Okay, kshame iti. Okay. Tasya krute pratignya anupalanam क्षमिष्यामि अपि वक्तुं शक्नुमः। क्षमिष्यामि, क्षमयिष्यामि अपि क्षमिष्यामि। तस्य पूर्वं शिशुपालस्य वधः उचितः नास्ति। अस्तु, तत्र क्षमयिष्यामि अथवा क्षाम्यति तथा एव रूपं भवति किल, अहं सम्यक् न स्मरामि। क्षम्, अस्तु, आत्मनेपदी एकः धातुः अस्ति। क्षाम्यामि, क्षाम्यति एवं रूपमस्ति। अस्तु, there are many dhatus with ksham with the same meaning. अस्तु, चिन्ता मास्तु।
श्रीकृष्णः प्रतिज्ञाबद्धः तत्र प्रतिज्ञाभङ्गं कर्तुम् उचितः नास्ति। सत्यं सत्यम्। अतः यागयात्रा उचिता। श्रीकृष्णः अपि उद्धवस्य सजेशन् अभिप्रायम् अभिप्राय सः सन्तुष्टः भवति। यज्ञयात्रां कर्तुं निश्चयं करोति। उत्तमम्। अस्तु, अत्र एकः प्रश्नः, शिशुपालस्य 100 अपराधान् इति अस्ति। अत्र वयं किं विशेषणविशेष्यभावत्वेन शब्दद्वयम् अस्ति चेत् वयं जानीमः किं यत् यल्लिङ्गं यद्वचनं या च विभक्तिः विशेषस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य अपि इति। परन्तु अत्र विशेष्यं तु द्वितीया बहुवचने अस्ति, विशेषणं तु द्वितीया एकवचने अस्ति, 100 अपराधान्। किमर्थम्? 100 इति संख्यावाचकः तत्र एकवचने एव भवति। It is always in 20 इति अस्ति, 20 from 20 you have to use it like that. सत्यं। You can also say aparada shatam, also shatam aparadhan. Both ways you can say. Oh, both are correct, is it? Aparada shatam is this thing. Oh, aparada shatam, yeah. Then it's a samasa padam. Then it's a samasta padam, right? It's not, But here also, I think she said after 20, I think you always use it as a singular, shatam. Okay, so you can only use it as a singular. Okay. There is no alternate form if you separate it. Ataha, so the visheshana visheshya bhava, the karika that we learn, yat lingam, yat vachanam, that is not applicable in all cases. Okay. Sarvada nasti. Atra ekaha apavadaha vishyate. Shatam ide anyasu vibhaktishu api idanim aham shataya daridrebhyah dhanam dadami iti. शताय दरिद्रेभ्यः शताय एव न तु शतेभ्यः दरिद्रेभ्यः एव। अस्तु, अग्रे गच्छामः। धन्यवादः। एषः भागः अवगतः इति चिन्तयामि। प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। अस्तु, वयम् अग्रिमं भागं पठामः। प्रयाणवर्णनं पृष्ठसङ्ख्या 170। इदानीं Ram Mahodaya Bhavan. So that Karyadvayam also you can explain in the same manner. Karyadvayam api. Kim Karyadvayam api? I mean, in the same way you can explain that. Tada Karyadvayam api bhavishyati. That Karyasya dvayam. Dvayam, it is a... It's a samasta padam, right? So it's a samasta padam. Samasta padam. Satyam. Tasya ekavachana रूपम् एव। अस्तु, राम महोदय नमस्कारः। भवान् पठितुम् अर्हति किल? प्रयाणवर्णनं। श्रीकृष्णः राजसूययागाय इन्द्रप्रस्थं गन्तुं निश्चितवान्। प्रयाणम् आरब्धम्। श्रीकृष्णेन सह सर्वे यादवाः परिजनाः अन्तःपुरस्त्रियश्च प्रस्थिताः। अन्तःपुरस्त्रियः च प्रस्थिताः। द्वारकानगरात् श्रीकृष्णस्य प्रयाणम्। तन्नगरं मनोहरम्। नगरस्य मार्गेषु रत्नानां राशिरेव आसीत्। राशिः एव आसीत्।
द्वारकानगरं समुद्रतीरे अस्ति। समुद्रतीरमार्गेण श्रीकृष्णस्य प्रयाणं। ततस्ते सर्वे अपि रैवतकपर्वतस्य समीपम् आगतवन्तः। स पर्वतः अपि रमणीयः एव। पर्वतस्य सौन्दर्यं पश्यन्नस्ते सर्वे अपि तत्रैव जलक्रीडासु मग्ना अभवन्। ततः सर्वे ते प्रयाणं कुर्वन्तः यमुना नदी समीपम् अगच्छन्। यमुनां तीर्त्वा ते इन्द्रप्रस्थात् बहिरागताः। अस्तु, एतत् सर्वं किमर्थं वर्णितम् इति न it seems like a sideline. They are doing this journey, they see beautiful things. मागस्य त्रयोपि अस्ति इति अस्ति किल? प्रायः अस्ति। उपमा कालिदासस्य मागस्य त्रयोपि अस्ति किल? अस्ति। अनन्तरं श्रीकृष्णस्य यागमनवृत्तान्तः। श्रीकृष्णस्य आगमनवृत्तान्तः इत्युक्ते किं? The news of Krishna's coming. राजधान्यां प्रसृतः। वृत्तान्तः इत्युक्ते अरेञ्ज्मेण्ट्स्। न वृत्तान्तः इत्युक्ते वार्ता, news of Krishna's coming. राजधान्यां प्रसृतः। युधिष्ठिरः महान्तम् आनन्दम् अनुभूतवान्। परिवारसहितस्य श्रीकृष्णस्य स्वागताय सः राजा अनुजैः सह सहसा प्रस्थितः। इन्द्रप्रस्थनगरस्य बहिर्भागे श्रीकृष्णपरिवारः युधिष्ठिरपरिवारश्च अमिलत्। श्रीकृष्णः रथात् अवतीर्य युधिष्ठिरं नमस्कृतवान्। युधिष्ठिरः अपि श्रीकृष्णं प्रति आलिङ्गितवान्। ततः सर्वे अपि प्रीत्या आलिङ्गितवान्। ततः सर्वे अपि यागमण्डपं प्रति प्रस्थिताः। अस्तु, सुलभमेव। अत्र प्रश्नाः सन्ति वा? किमपि न अवगतं वा? अस्तु, तर्हि अस्तु, वयम् अग्रिमं भागं कुर्मः। अस्तु, श्रीकृष्णः ज्येष्ठः वा युधिष्ठिरः ज्येष्ठः वा? अहं न जानामि महोदय, भवती एव वदेत्। उत्तमप्रश्नः। श्रीकृष्णः नमस्कृतवान् किल युधिष्ठिरं नमस्कृतवान्। प्रायः युधिष्ठिरः एव ज्येष्ठः। युधिष्ठिरः अपि श्रीकृष्णं आलिङ्गितवान्। अस्तु, श्रीकृष्णः रथात् अवतीर्य युधिष्ठिरं नमस्कृतवान्। अत्र नमस्कृतवान् इत्युक्ते साष्टाङ्ग नमस्कारं वा जस्ट् साल्युटेशन् वा? सल्यूटेशन् इति अवगन्तव्यं वा इति न। अस्तु, किन्तु युधिष्ठिरः आलिङ्गनमेव कृतवान्। अग्रिमवाक्ये प्रति very affectionately. तादृशमेव अस्ति तत्र खलु। प्रायः युधिष्ठिरः एव अग्रजः, ज्येष्ठः इति चिन्तयामि। अस्तु, तथा भवतु। उत्तमः प्रश्नः। अस्तु, धन्यवादः राम महोदय। इदानीम् अग्रे अन्तिमं भागं पठिष्यामः।
हेमा महोदय भवती पठति वा? न श्रूयते किमपि। One minute. Page 98, 90. No? 80. Oh, sorry, 90. 18, okay, Page 90. शिशुपालस्य वधः श्रीकृष्णः युधिष्ठिरः अन्ये सर्वे अपि सभाभवनम् आगतवन्तः कुशलप्रश्नानाम् अनन्तरं राजसूययागः समारब्धः वैभवपूर्णः यागविधिः समाप्तः अभवत् यागस्य अन्ते सदस्यपूजा इति विधिः अस्ति तां पूजां स्वीकर्तुं कः अर्हः कः समर्थः इति धर्मराजः भीष्मं पितामहम् अपृच्छत् तदा भीष्मः श्रीकृष्णः एव सर्वोत्तमः पूजार्हः इति अकथयत् भीष्मः श्रीकृष्णस्य प्रभावं पराक्रमम् अवतारान् च अवर्णयत् ततः युधिष्ठिरः कृष्णस्य पूजाम् अकरोत् सभायां कृतां श्रीकृष्णस्य पूजां चेदिराजः शिशुपालः न असहत स श्रीकृष्णस्य शत्रुः शिशुपालः कोपेन धर्मराजं भीष्मं च गर्हितुमारब्धवान् नीचस्य गोपस्य चोरस्य कृष्णस्य पूजा किमर्थम् अयोग्यस्य इयं पूजा भवति अयं भीष्मः वृतापलितः मूर्खः इत्यनिन्दत् वादविवादः प्रवृत्तः तदा पुनरपि भीष्मः कृष्णस्य स्तोत्रं कृतवान् अनेन शिशुपालः कोपेन उन्मत्तः अभवत् सः सभां परित्यज्य बहिर्गतः शिशुपालपक्षीयाः नृपाः अपि बहिर्गताः ततः शिशुपालः कृष्णेन सह युद्धं कर्तुं निश्चितवान् तस्य सैनिकाः परिवारजनाश्च आगामि दुःखं परिकल्प्य दुःखिताः मध्ये शिशुपालः दूतं युधिष्ठिरस्य सविधे प्रेषितवान् दूतः सभाम् आगत्य कृष्णाय उपदेशं कृतवान् शिशुपालः शूरः सः युद्धसन्नाहं करोति त्वं तं शरणं गच्छ इति इदं श्रुत्वा सात्यकिः कुपितः सः उचितमुत्तरं दत्तवान् पुनः अपि दूतः शिशुपालं प्रशंसन् श्रीकृष्णं निन्दन् वचनानि उक्तवान् इदं श्रुत्वा सर्वे नृपाः कुपिताः दूतः प्रतिनिवृत्तवान् उभयपक्षीयाः युद्धाय स्थितवन्तः युद्धं घोरं समारब्धम् अन्ते श्रीकृष्णस्य शिशुपालस्य च द्वन्द्वयुद्धं जातं तदा श्रीकृष्णश्चक्रायुधेन शिशुपालं प्राहरत् तेन अघातेन शिशुपालः मृतः सज्जनानाम् आघातेन शिशुपालः मृतः सज्जनानां सुखं च जातं अस्तु अहम् अत्र सम्यक् न अवगच्छामि अत्र अस्तु भवती परिच्छेदद्वयस्य अर्थं वदति वा सभायां कृतां श्रीकृष्णस्य पूजां चेदिराजः इत्युक्ते किम् Chediraja, the king of Chedi. Kingdom. Oh. Chedi is the kingdom. Chedi is the kingdom. शिशुपालस्य राज्यस्य नाम Chediraja. And which one else you are asking? अत्र क्षम्यताम् अत्र अस्तु तर्हि शिशुपालः सम्यक् विशेष्य भावं जानाति everywhere he is very grammatically correct not politically correct but grammatically correct अस्तु एवं कृत्वा सः कुपितः शिशुपालः
तत् निवृत्तः अभवत् he left from there बहिर्गता तदनन्तरं कथं युद्धं प्रारब्धम् युद्धं कर्तुम् इष्टवान् अतः दूतमपि प्रेषितवान् दूतः प्रेषितवान् अस्तु अस्तु यद्यपि सः बहिर्गतवान् तदनन्तरं सः सविधे इत्युक्ते किम् सविधे इत्युक्ते समीपं किल सविधे इत्युक्ते per protocol विधिना सह that is what is savidhe following the as per the protocol as per the rule एवं वा युद्धात् आरम्भात् saramam when you say along with Rama ramena saha like that I think that is what it means savidhi savidhi proximity of the savidham astu savidham according to rule or precept savidhe near yes अस्तु समीपम् एव चिन्तयामि समीपं कुत्र अस्ति तत् शब्दं युधिष्ठिरस्य विभक्तिः कः सविधे सप्तमी अस्ति वा सविधे सप्तमी इति सविधि अत्र अकॉर्डिंग टू रूल इति न उचितम् इति मन्ये युधिष्ठिरस्य सविधे इति कथं भविष्यति युधिष्ठिरस्य सविधे तादृश अर्थः न अत्र उद्देशः इति मन्ये ओके युधिष्ठिरस्य समीपे एव समीपे proximity okay yeah that proximity युधिष्ठिरस्य मार्गे प्रेषितवान् इति okay yeah युधिष्ठिरस्य सविधे yeah परन्तु अहं चिन्तितवती द्वन्द्वयुद्धे किमपि आयुधं न प्रयोक्तव्यम् इति कथं श्रीकृष्णः चक्रायुधेन वधं कृतवान् Dvandvayuddha is just one on one, right? One on one. It can be with anything, right? Yeah, between the two. आयुध प्रयोगम् अपि अन्तिमे दुर्योधनेन सह भीमः द्वन्द्वयुद्धमेव मल्युद्धमेव आयुधं नास्ति मल्युद्धमेव तादृशम् अस्तु अस्तु तर्हि परन्तु अत्र एव मम भ्रमः जातः अत्र त्वं तं शरणं गच्छ अस्तु दूतः आगत्य कृष्णाय उपदेशं शिशुपालः शूरः शिशुपालस्य शरणं कृष्णं गच्छतु कृष्णं वदति कृष्णः शिशुपालस्य शरणं शिशुपालं शरणं गच्छ इति you surrender to Shishupala is asking Krishna सः शूरः शिशुपालः शूरः इति वदति and the Duta has that audacity to say that पुनरपि दूतः शिशुपालं प्रशंसन् श्रीकृष्णं निन्दन् वचनान् उक्तवान् so I think they're just giving him the opportunity to they're giving him the opportunity to complete the instigates Krishna to complete the 100 insults to complete the 100 insults so that he can okay अस्तु उत्तमं धन्यवादाः प्रश्नान् भवन्तः सर्वे स्वयं कुर्वन्तु अस्तु एतेन कथा समाप्ता शिशुपालवधम् इति अनन्तरं किरातार्जुनीयम् इति कथा अस्ति तद् वयं अग्रिमे वर्गे अथवा
कस्मिन् अपि एकस्मिन् वर्गे कुर्मः। इदानीं वयं किञ्चित् लकाराणां विषये किञ्चित् चर्चां कुर्मः। गतकक्षायाम् एवं चर्चितम् आसीत्। गतकक्षायाम् एवम् अत्र इदानीं भवन्तः जानन्ति। अस्तु, शिक्षा स्तरे क्रियापदानां विषये तावती चर्चा नास्ति। क्रियापदानां विषये शिक्षापरीक्षायां तु अत्र किम् अन्वयरचना, अपि च शतृशानच् प्रत्ययौ, अनन्तरं किं लौकिकन्यायाः, सन्धयः, विसर्ग व्यञ्जनसन्धि एवं. But going by the last exam, there also absolutely no grammar. Parichaya parikshayam व्याकरण विषये किमपि न आसीत्. आसीत्. तदेव अहं वदामि. Whether they've changed the format, I don't know. परीक्षायां यान् अंशान् पाठितान् तानपि पुनः पठनीयं वा शिक्षा परीक्षार्थं? परिचयविषयः वा प्रवेशपुस्तकात् वा किमपि प्रश्नः न आगच्छति वा? न आगच्छति। परन्तु इण्डिया परीक्षायां, भारतस्य परीक्षायां तादृशम् अस्ति इति मन्ये। अमेरिका देशस्य परीक्षायां तु पूर्वतनपाठान् अपि स्मर्तव्याः इति मन्ये। एवं वा? सुभाषितं तत् किमस्ति, सूक्तयः, प्रवेश तादृशमपि पृच्छन्ति वा? परन्तु परिचय परीक्षा इदानीं अहं लिखितवती, तस्मिन् इट् वास् मोर् डिस्क्रिप्टिव्. भवती तु परीक्षा कृतवती किल? Right, we are doing Madras, what is it, Coimbatore. But the same we'll be doing, na? The same we should be doing. शिक्षास्तरः किञ्चित् उच्चस्तरः किल? शिक्षास्तरः किञ्चित् उच्चस्तरः अस्ति, किन्तु I think syllabus, I don't think you need to cover the previous ones. परिचयपरीक्षायाम् अपि पुस्तकस्थ व्याकरण प्रश्नाः किमपि न. For that level, even they were not asked. Yeah, we were very disappointed. Yeah, we were very disappointed. We did a lot of grammar. आम्, राजपालयं केन्द्रात् परीक्षाः तु बहु सुलभाः एव, ते कठिनाः न सन्ति. I think the level is much lower than the other centers. SBUSA. निश्चयेन SBUSA स्तरात् अधः एव. It will be much easier. But that is what we will be writing, no? This. तदेव. Yeah, we will be writing Rajapalayam. Yeah. We will be writing. But you people wrote the USA exam in the first two? No, we always wrote Rajapalayam. That's why I'm saying Swayam Kritavati. She did it herself, and I think a few more students are there who wrote it on their own. Okay. From SBUSA. परन्तु SBUSA परीक्षाः पश्यामः चेत् तासां स्तरः श्रेष्ठः एव इति भाति. It is a little higher than what we will get in Rajapalaya. अस्तु, चिन्ता नास्ति. इदानीं किं कण्ठस्थीकरणानि विषयानि विषयाः बहवः. कण्ठस्थीकरणार्थं विषयाः के इत्युक्ते अत्र कथाः, सूक्तयः, सुभाषितानि, प्रहेलिकाः, लौकिकन्यायाः. तत्रापि प्रश्नाः वित् रेफरेन्स् टु काण्टेक्स्ट् इति आगच्छन्ति. मध्ये किञ्चित्
कठिनमस्ति तादृशः प्रश्नः मध्ये मध्ये एकं पदं स्वीकृत्य प्रश्नान् पृच्छन्ति अतः सर्वं सम्यक् मनसि अस्ति चेत् एव उत्तरं दातुं शक्नुमः नो चेत् क्लेशाय एव सत्यं सत्यं तस्य कृते पुनरावलोकनं कर्तुम् आवश्यकम् सत्यं वयं कुर्मः इतः परम् अन्वयरचनायाः पुनरावलोकनम् एतत् सर्वं करिष्यामः अस्तु अस्मिन् वर्गे अवशिष्टे समये अहं लकाराणां विषये किञ्चित् इतोपि वक्तुम् इष्टवान् गतकक्षायां वयं एवं लिखितवन्तः अत्र 10 लकाराः सन्ति 10 लकारेषु अत्र कथं क्रमः भवति इत्युक्ते अत्र एतदपि वयम् उक्तवन्तः लट् इति भवति तदनन्तरं ल प्लस् इ उ ऋ ए ओ लट् लिट् लुट् दृट् लिट् लोट् इति 6 लकाराः सन्ति अनन्तरं 4 लकाराः एवं ल लि लु दृ इति लङ् लिङ् लुङ् दृङ् इति एवं 10 लकाराः सन्ति अत्र लिङ् लकारस्य किं प्रभेदद्वयम् अस्ति विधिलिङ् आशीर्लिङ् इति अस्तु अहं चिन्तयामि कोऽपि पृष्टवान् सजीव महोदयः इति चिन्तयामि लकाराणां नाम्नः फ्रम् द नेम् वयं तस्य अर्थम् अवगन्तुं शक्नुमः वा इति तद् तथा नास्ति we cannot understand these are all randomly chosen to be the name by the combination of the name we cannot make out anything about the meaning अस्तु इदानीं वयं किं कुर्मः पट् इति धातुं स्वीकुर्मः अथवा भू इति धातुं स्वीकुर्मः भू इति धातुः वयं सर्वे जानीमः एतं धातुम् उपयुज्य प्रत्येकं लकाराणां कृते एकं वाक्यं रचयामः इति प्रथमं तथा वयं अस्माकं अर्थ अवगमनार्थं कुर्मः अस्तु इदानीं अस्तु परमेश्वरन् महोदय भवान् भू इत्यस्य लट् लकार रूपेण एकं वाक्यं कृपया वदतु वदामि श्रूयते वा श्रूयते अस्माकं वर्गस्य शिक्षकः अयवर्धमहोदयः भवति अस्तु अस्माकं वर्गस्य शिक्षकः अस्तु महोदयः अस्ति अस्ति भवति एवम् अत्र पश्यन्ति चेत् भवति इति वर्तमानकालरूपम् अत्र तु कोऽपि संशयः न भवेत् सुलभमेव भवति इति अतः अत्र चर्चा मास्तु अग्रे वयं गच्छामः भवान् एव लोट् लकारम् उपयुज्य एकं वाक्यं वदतु भवतु भू इति धातु उपयुज्य वा आम् इति धातुम् उपयुज्य भवान् उत्तीर्णः भवतु इति अध्यापकः उक्तवान् भवान् वा भवन्तः वा भवान् उत्तीर्णः भवतु इति अध्यापकः उक्तवान् अथवा कामितवान् किमपि एवम् अस्तु अत्र पश्यन्तु भवतु इति लोट् लकारः अस्ति लोट् लकारस्य केषु अर्थेषु उपयोगः भवति केषु अर्थेषु
आज्ञायां अनन्तरं प्रार्थना अपि प्रार्थना अनन्तरं अत्र भवान् उत्तीर्णः भवतु इति आज्ञा वा प्रार्थना वा अथवा अन्यत् वा अन्यत् आशी आशी is it आशीर् आशिषः आशिष आश्रयः वा आशी आशिषः आशिषः एवं तथा किमपि अस्तु अनन्तरं इच्छा अपि इच्छा अत्र सर्वे भवन्तु सुखिनः इति सर्वे भवन्तु सुखिनः तत्र आशिः प्रार्थना वचनं किमपि प्रार्थना अपि वक्तुं शक्नुमः सम्यक् प्रार्थना तु सामान्य किं प्रार्थना तु भवान् कृपया किम् एतत् करोतु request that is a request and prayer प्रार्थना as you pray प्रार्थना प्रेयर इत्यस्य अपि अर्थः अस्ति इच्छा especially that सर्वे भवन्तु सुखिनः is that is what it says it's prayer the prayer किं सुखी भव इति एकः ज्येष्ठः आशीर्वदति चेत् तर्हि आशीः अथवा इच्छा इति वक्तुं शक्नुमः एवम् अतः एतेषु सन्दर्भेषु लोट् लकारस्य प्रयोगः दृश्यते अनन्तरं लङ् लकारः इदानीं वेङ्कटरामन् महोदय भवान् कृपया लङ् लकारम् उपयुज्य एकं वाक्यं ह्यः एका घटना अभवत् घटना अभवत् एवम् अत्र भूतकाले भूतकालं दर्शयितुम् अत्र वर्तमाने अस्तु अत्र इदानीं पश्यामः चेत् प्राचीनेषु ग्रन्थेषु वस्तुतः कालिदासस्य ग्रन्थेषु इति न वक्तुं शक्नुमः तस्मादपि प्राचीनकाले इदानीं वेदेषु तस्मिन् समये यस्मिन् समये संस्कृतं मातृभाषया उक्तम् आसीत् तस्मिन् समये तु भूतकालनिर्देशनार्थं बहवः बहवः लकारः अथवा बहूनि रूपाणि सन्ति लङ् एकः एव लङ् तु जनाः किं वदन्ति तस्मिन् प्राचीने काले तु लङ् किम् अनद्यतने भूते इति वदन्ति अनद्यतने भूते केचन remote past right remote नास्ति अत्र अनद्यतने happened before remote will be paroksha remote is paroksha no सत्यं paroksha bhutakaal अत्र अनद्यतने भूते नाम यत् अस्मिन् दिने अस्तु अस्मिन् दिने इत्युक्ते something that happened before today इति वदामः but actually the intent of the meaning is it is in the past इदानीम् आङ्ग्लभाषायां अस्तु यत् अहम् इदानीं वदामि तत् भवतां किम् आलोचनार्थमेव चिन्तनार्थमेव it is not how the language is used today in today's language lang is used for anything in the past एवम् अभवत् परन्तु प्राचीनेषु कालेषु maybe in 2000-3000 BC तस्मिन् समये संस्कृतं मातृभाषा रूपेण जनाः उपयुक्तवन्तः तस्मिन् समये एवं अभवत् इति no one can verify but looking at the language development it seems like that Angla bhashayam idanim I used to work iti vadamaha I used to do
I did इति वयं वदामः I used to do इति imperfect past इति वयम् आङ्ग्लभाषायां वदामः And you say, no, I have done and I had. Have, yeah, have and I had. have and I had. There is a तत् difference. More or less the same. परन्तु तद् संस्कृते अन्यथा वदामः we will use तवतु प्रत्यय for that अत्र अहं यत् वदामि तत् क्रियापदानां विषये एव so the action that happened in the past but not in the immediate past I used to work mama it is not I used to work cannot refer to something that happened immediately in the past अत्र अद्यतने अनद्यतने इति वैयाकरणाः वदन्ति but in comparison with other languages in comparative linguistics it is believed that this is the imperfect past the congruent of the imperfect past एवं चिन्तयन्ति it is nothing is 100% concrete but this is what people think अस्तु अतः अहं संस्कृतव्याकरणे अहम् अद्य प्रातःकाले 6 वादने किं कार्यम् अकुर्वम् इति वक्तुम् अकरवम् इति वक्तुं न शक्नुमः अहं प्रातःकाले पुस्तकम् अपठम् इति वक्तुं न शक्नुमः इति जनाः वदन्ति so strictly according to Sanskrit Vyakaranam you cannot say that because it is immediate past you have to use a different lakara parantu idanintana kale tad vaktum shaknumah eva aham pratah kale pustakam apatham evam vaktum shaknumah asmin kale astu anantaram ling iti vidhiling ashirling iti इदानीं कः विधिलिङ् लकारम् उपयुज्य भू धातुम् उपयुज्य एकं वाक्यं वक्तुं शक्नोति कः वा का संस्कृतकेन्द्रवर्गम् आरम्भं भवेत् संस्कृतकेन्द्रवर्गस्य आरम्भं भवेत् केन्द्रस्य वर्गः आरम्भः भवेत् केन्द्रस्य वर्गस्य आरम्भः भवेत् वा भवेत् तर्हि एतस्य कः अर्थः It might start tomorrow उत्तमम् ओ श्वः साध्यं संभावना इति possibility एवं संभावना इति व्याकरणे श्रूयते संभावना इत्युक्ते possibility श्वः वर्षा भवेत् मेटलॉजिकल डिपार्टमेंट अस्तु भवेत् इति अहं मन्ये किं ह्यः वृष्टिः भवेत् भूतकालः अद्य वृष्टिः भवेत् अद्य वृष्टिः भवेत् अद्य रात्रौ वृष्टिः भवेत् इति वक्तुं शक्नुमः so it might be there it might not be there अतः संभावनार्थे एकः विधिलिङ् लकारस्य उपयोगः अस्ति अनन्तरं कस्मिन् सन्दर्भे अस्ति should right should happen परीक्षार्थं सर्वे सिद्धाः भवेयुः अस्तु शैलजा महोदयायाः विधिः भवेम परीक्षा किं परीक्षार्थं सर्वे सिद्धाः भवेयुः This is Asha or hope? सिद्धाः or hope? भवेयुः इति should be आचार्य शैलजा महोदय वदति एवम् अतः भवेयुः इत्युक्ते
आज्ञा आज्ञा अथवा विधिः, it has to happen, it is an order. Order, yeah. वस्तुतः किं it for rules नियमानां कृते अत्र do not smoke, तेषु सन्दर्भेषु एवं मा भवेत्, should not happen, एवं तथा प्रयोगः अस्ति. It is a little more formal than lot lakarah. The agnya of lot lakara, it is a little more formal. Parantu punaha asmin kale tayoho lot vidiling lakarayoho bedaha tavan na drishyate. Idanim sarve bhavantu sukinaha, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत् इति भवति, मा कश्चित् दुःखभाग् भवतु इति नास्ति, परन्तु अन्येषु सर्वेषु वाक्येषु सर्वे भवन्तु सुखिनः, सन्तु निरामयाः एवं. So the vidiling can also be used in the sense of lot lakara also. They are very very similar, vidiling and lot. In today's language, vidihi punaha prarthana ashihi icha etat sarvam. Vastutaha in Paniniya Vyakaranam, he gives a long list of situations in which we can use ling. Atra Maharshina uchyate vidhi कोपि जानाति वा विधि निमन्त्रणामन्त्रणादिष्ट संप्रश्न प्रार्थनेषु लिंग इति. So there are many contexts in which we can use ling iti, and ling is in usage, in language usage, it overlaps heavily with lot iti. Anantaram ashirling upayujya kopi ekam vakyam vaktum shaknoti va. परीक्षा सरला भूयात्. परीक्षा सरला भूयात्. अस्तु, वस्तुतः this that's a specific connotation to ashirling. It is usually for blessings. There is one thing, Tejasvi Bhuyasam, somewhere in some mantram it comes, no? Tejasvi Bhuyasam. Shubham Bhuyat iti बहुत्र दृश्यते. शुभं भूयात्. अनन्तरं तेजस्वी भूयासम् इति, भूयासं सुवीरः एवं बहुत्र दृश्यते. भूयासम् इस् द उत्तमपुरुष एकवचनरूपम्. अहं भूयासं, मे ऐ बिकम् बी तेजस्वी इति तत्र आशीर्लिङ्ग् लकारस्य प्रयोगः. Somewhat overlaps with vidiling and lot also, in the sense of ashi. We can give blessing to ourselves. Blessing ityukte astu atra ichha asti. It is a hope, atava tata kimapi ichha. May I be victorious. Wishful thinking. Satyam. Actually, that ma kaschit dukkha bhag bhave, there is another version. Ma kaschit dukkham apnuyat. That is also the same thing, no? Apnuyat also. Ashish. There is another version of that line. We were taught like the ma kaschit dukkham apnuyat. That is also ashirling only, I think. Vidiling iti astu kimapi one of the linga. Bhavit. Okay. Uttamam. Anantaram litlakaram vayam janimah iti chintayami atah tatra tavati charcha mastu. Litlakarah kopi astu ekam vakyam vadati va. Swaha vargaha na bhavishyati. Swaha vargaha na bhavishyati. अग्रिमे मासं भविष्यति. Swaha vargaha na bhavishyati iti vastutah vyakarana drishtya anuchitam. Tadeva इदानीम् अस्मिन् काले सम्यक् एव, परन्तु लिट् लकारः पुनः अनद्यतने क्षम्यताम्
अद्यतने वा अद्यतने सामान्य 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 एवं वा अनद्यन भविष्यत्काल सामान्य सामान्य वा सामान्य अहमपि भविष्यति एवं वा अस्तु सामान्य भविष्यति चेत् सम्यक् एव यू कैन यूस् लिट् फॉर एनीथिंग इन द फ्यूचर जनरली इट इज अ फ्यूचर टेन्स एवं वक्तुं शक्नुमः अस्तु What is सामान्य भविष्यति? General future can be used for anything in the future, whether it happens 100 years in the future or 1 second in the future. किमपि we can use इति अर्थः. परन्तु अहं सम्यक् न स्मरामि. महोदयः वदति सामान्य भविष्यत् अहमपि चिन्तयामि एवं भवेत् इति. अस्तु अग्रिमे वर्गे अहम् एतद् दृढीकरोमि. अस्तु इदानीं वयं किं कुर्मः अग्रिमे वर्गे एतद् अनुवर्तयामः परन्तु रूपाणि इदानीं किञ्चित् वदन्तु यावत् जानन्ति तावत् वदन्तु लिट् लकारस्य रूपं भू धातोः रूपं किं भवति बभूव बभूव इति अस्तु लृङ् लकारस्य अभविष्यत् अभविष्यत् अस्तु लुट् लकारस्य लुट् what is लुट् अनद्यनतन भविष्यत्काल भविता भविता उत्तमं भविता लुङ् लकारस्य लुङ् अभूत् लुङ् अभूत् इति अभूत् लुङ् इस् अभूत् लुङ् इस् अभूत् अभूत् लेट् लकारः वेदे एव परन्तु रूपाणि सन्ति प्रायः कुत्रापि न दृश्यते सो फॉर एग्जांपल इन ashtadhyayi.com or wherever लेट् लकारस्य रूपाणि न दत्तानि न भवन्ति परन्तु रूपाणि सन्ति there are actually multiple forms even for lung lakara there are multiple forms परन्तु लेट् लकारस्य निमित्तं भवाति अथवा भाविष्यति एवं रूपाणि सन्ति we will look at महोदय कुतः प्राप्तुं शक्नोमि लेट् लकारस्य विषये लेट् लकारस्य पुस्तकं किमपि अस्ति वा पुस्तकम् अस्ति वा रूपाणि कुत्र प्राप्तुं शक्नोमि रूपाणि एवं किं साक्षात् प्राप्तुं न शक्नुमः so there is no book that will give you the रूपाणि as such Google will not give Google no so the thing is late lakara is a bahu prakara lakarah there are many forms of late lakara atra sip iti uchyate so sip meaning the ish iti agachati evam if you want to know how to conjugate for late lakara the Siddhanta Kaumudi last chapter is for Veda Veda prakarah evam Laghu Siddhanta Kaumudyaah api evam asti iti chintayami aham samyak na janami and also in many western authored books nani McDowell athava there are many western authors in their books you can see the conjugation for late lakara but as a convention Indian authors do not give conjugation for late lakara because they are associated with Vedas so यदि वयं गुरुकुल रीत्या पठामः तत्र लेट् लकार रूपाणि तस्य अर्थाः एतत् सर्वं बोध्यन्ते परन्तु अन्यथा तावत् न उच्यते इदानीं बहुषु मन्त्रेषु धीमहि इति आगच्छति प्रचोदयात् इति आगच्छति एतत् सर्वं वस्तुतः लेट् लकार रूपाणि एव if you search for dhimahi in ashtadhyayi.com you won't get anything chodayat api vayam kimapi na prapnumah
because it is late lakara rupam. There are meanings of late lakara. Vayam agrime varge tat sarvam patishyamah. Astu. एवं समयः जातः, क्षम्यतां, किञ्चित् अधिकः अभवत्, अनन्तरं वयम् इदानीं समापयामः। अहं मङ्गलं वदामि, अनन्तरं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। अस्तु अस्तु, लेट् लकारस्य विषये इतोपि एकं वदामि। पुष्पादीक्षितमहोदया इति बहु प्रसिद्धा वैयाकरणी अस्ति। तस्याः एकं पुस्तकम् अथवा यूट्यूब् वीडियो अपि अस्ति लेट् लकारविषये। ये जिगमिषवः सन्ति ते कृपया तद् पश्यन्तु। जिज्ञासुः सन्ति, जिज्ञासिषवः। अस्तु, इदानीम् अहं मङ्गलं वदामि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। अस्तु, सर्वेभ्यो धन्यवादाः, नमस्काराः च। धन्यवादाः। इमे वर्गे धन्यवादः महोदय। धन्यवादाः। धन्यवादाः। अस्तु, प्रश्नाः न सन्ति चेत् अहं समापयिष्यामि।